शोभित कौस्तुभः पद्मनाभो देवगर्भश्चन्द्र सूर्य विलोकनः जगन्नाथो लोकनाथो नीलाद्रीशः परो हरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः। कंबुपाणिः चक्रपाणिः पद्मनाभो नरोत्तमः जगतां पालको व्यापी सर्वव्यापी सुरेश्वरः लोकराजो देवराजः शक्रो भूपस्य भूपतिः नीलाद्रिपतिनाथश्च अनन्तः पुरुषोत्तमः। तार्क्ष्योऽध्यायः कल्पतरुः विमला प्रीतिवर्धनः बलभद्रो वासुदेवो माधवो मधुसूदनः दैत्यारिः पुण्डरीकाक्षो वनमाली बलप्रियः ब्रह्मा विष्णु वृष्णिवंशो मुरारिः कृष्णकेशवः। श्रीरामः सच्चिदानन्दो गोविन्दः परमेश्वरः विष्णुर्जिष्णुर्महाविष्णुर्प्रभविष्णुर्महेश्वरः लोककर्ता जगन्नाथो महीकर्ता महाजशः महर्षिः कपिलाचार्यो लोकचारी सुरो हरिः। आत्मा च जीवपालश्च शूरः संसारपालकः एकोनेको मम प्रियो ब्रह्मवादी महेश्वरः द्विभुजश्च चतुर्बाहुः शतबाहुः सहस्रकः पद्मपत्र विशालाक्षः पद्मगर्भ परो हरिः। पद्महस्तो देवपालो दैत्यारी दैत्यनाशनः चतुर्मूर्तिश्चतुर्बाहुश्चतुराननसेवितः पद्महस्तश्चक्रपाणिः शङ्खहस्तो गदाधरः महावैकुण्ठवासी च लक्ष्मीप्रीतिकरः सदा। विश्वनाथः प्रीतिदश्च सर्वदेवा प्रियङ्करः विश्वव्यापी दारुरूपश्चन्द्र सूर्य विलोचनः गुप्तगङ्गोपलब्धिश्च तुलसी प्रीतिवर्धनः जगदीशः श्रीनिवास
श्रीनिवासः श्रीपतिः श्रीगदाग्रजाः सरस्वती मूलाधारः श्रीवत्सः श्रीदयानिधिः प्रजापतिः भृगुपति भार्गवो नीलसुन्दरः जोगमाया गुणारूपो जगज्योनीश्वरो हरिः आदित्यः प्राणयोद्धारी आदौ संसारपालकः कृपाविष्टः पद्मपाणि रमूर्तिर्जगदाश्रयः पद्मनाभो निराकारः निर्लिप्तः पुरुषोत्तमः कृपाकारः जगद्व्यापी श्रीकरः शङ्खशोभितः समुद्रकोटिगम्भीरो देवता प्रीतिदः सदा सुरपतिर्भूतापतिर्ब्रह्मचारी पुरन्दरः आकाशो वायुमूर्तिश्च ब्रह्ममूर्तिर्जलस्थितः ब्रह्म विष्णु दृष्टिपालः परमोऽमृतदायकः परमानन्दसम्पूर्णः पुण्यदेहः परायणः धनी च धनदाता च धनगर्भो महेश्वरः पाशपाणिः सर्वजीवः सर्वसंसाररक्षकः देवकर्ता ब्रह्मकर्ता वसिष्ठो ब्रह्मपालकः जगत्पतिः सुराचार्यो जगद्व्यापी जितेन्द्रियः महामूर्तिर्विश्वमूर्तिर्महाबुद्धिपराक्रमः सर्वबीजार्थचारी च द्रष्टवेदपतिः सदा सर्वजीवस्य जीवश्च गोपतिर्मरुताङ्पतिः मनोबुद्धिरहङ्कार कामाद्रिक्रोधनाशनः कामदेवः कामपालः कामङ्गः कामवल्लभः शत्रुनाशी कृपासिन्धुर्कृपालुः परमेश्वरः देवत्राता देवमाता भ्राता बन्धुः पिता सखा बालवृद्धस्तनूरूपो विश्वकर्मा बड़ो बड़ा
ब्रह्म स्थूल ब्रह्म सुरेश्वरः जगद्व्यापी सदाचारी सर्वभूतस्य भूपतिः दुर्गपालः क्षेत्रनाथो रतीशो रतिनायकः परमः परपालकः अकारादिमकारान्तो मध्योकारः स्वरूपधृक् स्तुतिस्थायी स्वमपाश्च स्वाहाकारः स्वधाकारः कूर्मो वराहश्च नरसिंहश्च वामनः परशुरामो महावीर्यो रामो दशरथात्मजः देवकीनन्दनः श्रेष्ठो नृहरिः नरपालकः वनमाली देहधारी पद्ममाली विभूषणः जातिजूति प्रियः सदा बृहत्पिता महापिता ब्राह्मणो ब्राह्मणप्रियः कल्पराजः खगपतिर्देवेशो देववल्लभः परमात्मा बलो राज्ञं माङ्गल्यं सर्वमङ्गलम् सर्वबलो देहधारी राज्ञं च बलदायकः नानापक्षी पतङ्गानां पावनो परिपालकः वृन्दावन विहारी च नित्यस्थलविहारकः क्षेत्रपालो मानवश्च भुवनो भवपालकः सत्वं रजस्तमो बुद्धिरहंकार परोपिता आकाशंगः रविः सोमो धरित्री धरणीधरः निश्चिन्तो योगनिद्रश्च कृपाणुः देहधारकः सहस्रशीर्षा श्रीविष्णुर्नित्यो जिष्णुर्निरलयः सत्यदीक्षादिपालकः कमलाक्षः स्वयंभूतः कृष्णवर्णो वनप्रियः कल्पद्रुमः पादपारिः कल्पकारी स्वयं हरिः देवानां च गुरुः सर्व देवरूपो नमस्कृतः
कृष्णगम्यः स्वयं जसाः नारायणो नराणां च लोकानां प्रभुरुत्तमः जीवानां परमात्मा च जगद्वन्द्यः परोजमः भूतवासी परोक्षश्च सर्ववासी चराश्रयः भागीरथी मनोबुद्धिर्भव मृत्युः परिस्थिताः संसार प्राणयी प्रीतः संसार रक्षः सदा नानावर्णधरो देवो नानापुष्पा विभूषणः नन्दध्वजो ब्रह्मरूपो गिरिवासी गणाधिपः श्रीधरो हरिः महाज्योतिर्महावीर्यो बलवांश्च बलोद्भवः भूतकृद्भवनो देवो ब्रह्मचारी सुराधिपः सरस्वती सुराचार्यः सुरदेवः सुरेश्वरः अष्टमूर्तिधरो रुद्र इच्छामूर्तिः पराक्रमः महानागपतिश्चैव पुण्यकर्मा तपश्चरः दीनपो दीनपालश्च दिव्यसिंहो दिवाकरः अनाभोक्ता सभोक्ता च अविर्भोक्ता परोपरः मंत्रदो ज्ञानदाता च सर्वदाता परो हरिः परर्धिः परधर्मा च सर्वधर्म नमस्कृतः क्षमादश्च दयादश्च सत्यदः सत्यपालकः कंसरिः केशिनाशी च नाशनो दुष्टनाशनः शिव परमः परपालकः जगद्धाता जगत्कर्ता गोपगोवत्सपालकः सनातनो महाब्रह्म फलदः कर्मचारिणां परमः परमानन्दः परर्धि परमेश्वरः शरणः सर्वलोकानां सर्वशास्त्र परिग्रहः धर्मकृतिर्महाधर्म धर्मात्मा धर्मबान्धवः
सुरोहा च सुरेश्वराः भुवनेशः सर्वव्यापी भवेशः भवपालकः दर्शनीयश्चतुर्वेदः शुभङ्गो लोकदर्शनाः दर्शनीयश्चतुर्वेदः शुभङ्गो लोकदर्शनाः श्यामळः शान्तमूर्तिश्च सुशान्तश्चतुरोत्तमाः सामप्रीतिश्च रुक्प्रीतिर्जजुषोऽर्थर्वणप्रियाः श्यामचन्द्रश्चतुर्मूर्तिश्चतुर्बाहुश्चतुर्गतिः सर्वदेव पितामहः प्रह्लादस्य प्रीतिकरो ध्रुवाभिमानतारकः मण्डितः सूतनुर्दाता साधु भक्तिप्रदायकः ओंकारश्च परं ब्रह्म ओं निरालम्बनुरहिः सद्गतिः परमोहंसो जीवात्मा जननायकः मनश्चिन्त्यश्चित्तहारी मनोज्ञश्च पराधिकः ब्राह्मणो ब्रह्मजातीनाम् इन्द्रियाणां गतिः प्रभुः सम्भूतो विराट चैव सुरेश्वरः परात्परः परः पादः पद्मस्थः कमलासनः नानासन्देहविषयस्तत्त्वज्ञानाभिविभूतः सर्वज्ञश्च जगद्बन्धुर्मनोजज्ञतकारकः सम्भूत विप्रस्तु बाहु सम्भूत राजकः भरो वैश्यः पदो भूतः शूद्रो नित्योपनित्यकः ज्ञानीमानी वर्णदश्च सर्वदः सर्वभूषिताः अनादिवर्णसन्देहो नानाकर्मोपरिस्थिताः श्रद्धादि धर्म संदेहो ब्रह्मदेहः स्मृताननः संवरारिर्वेदापतिः सुकृतः सत्त्ववर्धनः सकलं सर्वभूतानां सर्वदाता जगन्मयः सर्वभूतहितैषी च सर्वप्राणिहिते रतः
सम्पत्तिदाता च कर्ता हर्ता तथैव च सदा नीलाद्रिवासी च न दास्यश्च पुरन्दराः शम्भुः सुरश्रेष्ठः कम्बुपाणिर्बलोऽर्जुनः जगद्धाता चिरायुश्च गोविन्दः गोपवल्लभः देवो देवो महाब्रह्म महाराजो महागतिः अनन्तो भूतसम्भवः समुद्र पर्वतानां च गन्धर्वाणां तथाश्रयः श्रीकृष्णो देवकी पुत्रो मुरारिर्वेणुहस्तकः जगत्स्थायी जगद्व्यापी सर्वसंसारभूतिदाः रत्नगर्भो रत्नहस्तो रत्नाकर सुतपतिः कन्दर्परक्षकारी च कामदेव पितामहः कोटिभास्कर संज्योतिः कोटिचन्द्र सुशीतलः कोटिकन्दर्पलावण्यः काममूर्तिर्बृहत्तपः मथुरापुरवासी च द्वारिको द्वारिकापतिः वसन्तऋतुनाथश्च माधवः प्रीतिदः सदा श्यामबन्धुर्घनश्यामो घनाघन समद्युतिः अनन्तकल्पवासी च कल्पसाक्षी च कल्पकृत् सत्यचारी सत्यवादी सदा स्थितः चतुर्मूर्तिश्चतुर्बाहु चतुर्युगपतिर्भवः रामकृष्णो जुगन्तश्च बलभद्रः